भूताभूमिसंस्थिता स्तेन तया शिवाज्ञया अपसरन्तु राक्षस पिशाच बेतालश्च सरीसृपाः। यज्ञकर्म करोम्यमिति भूमिसंस्कारकाले भवन्त्यः। त्वं पृथिवी त्वया धृता लोकानां त्वं च आधारनित्यं पवित्रवासनं कुरु वामं समर्पयामि सिद्धये सन्तो। ॐ गङ्गे च यमुनश्चैव गोदावरी सरस्वते नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधितो भव। कुरुक्षेत्र गया गङ्गा प्रभास पुष्कराणि च एतानि पुण्यतीर्थानि अर्घ्यजलेन पूजा द्रव्याणि प्रकीप्य। ॐ गङ्गाय नमः, यमुनाय नमः, कम्बोनिधये नमः, दशकलात्मने वह्निमण्डलाय नमः, द्वादशकलात्मने सोममण्डलाय नमः। ॐ जलबिम्बाय धीमहि मीनरूपाय धीमहि तन्नो जलं प्रचोदयात्। ॐ गङ्गे च यमुनश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधितो भव। ॐ इदं जलबिम्बाय धीमहि मीनरूपाय धीमहि तन्नो जलं प्रचोदयात्। इति अर्घ्यजलेन पूजा द्रव्याणि प्रक्षिप्य। अर्घ्यजलेन पूजा द्रव्याणि प्रक्षिप्य। ॐ आसन प्रतिष्ठा मन्त्रस्य मेरुपृष्ठ ऋषिसुशीतल छन्द कुर्वर देवता दक्षिणतमादाय शिरसे स्वाहा शिखाभूषण नेत्राभ्यङ्भूषट हृदयाय नमः कवच ॐ आङ्गाङ्गुष्ठाभ्यां नमः यन्तर्जनाभ्यां स्वाहा करतलकरपृष्ठाभ्यां अस्त्राय फट। ॐ भूतशुद्ध्यात्मने शरीरात्मा ऋषिः देवी गायत्री छन्दः मम पाप शरीर दक्षिणतमादाय वामे वामस्त्वं शरीरात्मा ऋषिः देवी गायत्री छन्दः मम पाप शरीर दहने विनियोगः। इदं भूतशुद्ध्यात्मने शरीरात्मा ऋषिः शिरसे स्वाहा शिखाभूषण नेत्राभ्यङ्भूतयाय नमः। इति विनियोगो हरि। ॐ अपवित्रो पवित्रो वा सर्वावस्थां गतो विवा जः स्मरत पुनरीकाख्यं सोह बाह्याभ्यन्तरशुचिः पापोऽहं पापकहं सर्वपापो हरो हरि सर्वक्लेशो हरो हरिः। ॐ वटो ब्रह्मा ऋषि गायत्री छन्द वटुर्देवता वटुरूपी ब्रह्मा विष्णु महेश्वर देवता वटुग्रहणे त्वं ब्रह्मा त्वं विष्णु त्वं देव महेश्वर। ॐ ह्रीं क्लीं वटुकाय नमः। वटुर्गन्ध सिन्दूरं पुष्पाभ्यां सम्पूज्यः। ॐ इदं भवतवासुसविते विनियोगः श्रीखण्ड चन्दनं दिव्य वर्णाढ्यो सुमनोहर विलोपेन सुरश्रेष्ठ चन्दनश्रमा पुण्यं भगवतवासुसविते विनियोगः। ॐ तस्य कुसुमं श्यामं पद्माख्यं पीतवासं कदम्बमालिनं कृष्णं ध्यायतां नास्ति दुर्गतिः इति वटुग्रहणे विनियोगः। वटुर्देवता वटु सर्वा पृथिवीं गच्छ पृथिवीं रोह पृथिवीं माहेसि धान्यमसि धिनुहि देवान् धिनुहि यज्ञाः धान्यमसि। ॐ कलशस्य मुखे रुद्र कण्ठे विष्णु समासिता मूलेस्तस्य सितो ब्रह्मा मध्यमातृ गणासुता कुखो च सागरा सप्त सप्त च दीपानि उदरे सर्वतीर्थानि चिन्तयित्वा प्रभुरे। ॐ जाफला निर्जाफलस्य अफला अपुष्पाय च आदिग्रं कलशं महत्त्वा पुनरुजानिवर्तेन हिरण्येन सविता रथेन देवयाति भुवनानि वसन् घटस्थां श्रीं शिरो भवः। यावत् पूजा करिष्यामि तावत् त्वं स्वस्तिरा भवः। भवतु वासुसविते। ॐ काण्डात् काण्डात् पुरोः पुरुषान्ते एवानुदुर्वव्रतनु सहस्रेण शतने च ऋषधारय नमः। हिरण्यः गर्भगर्भस्थं हिमबीजविभावसु अनन्तपुण्यफलदमतः सन्ति व्रजसमे। ॐ बदरी कण्टककारि सर्वशत्रुक्षयङ्कारि मम माङ्गल्यवृद्धि त्वं वरोहं देहि दरितं विनियोगः। भगवत वावदरी कण्टककारे सर्वशत्रुक्षयङ्कारे मम माङ्गल्यवृद्धि त्वं वरहं देहि दरितं बदरी पत्रिणं तुभ्यं सम्प्रदत्ते सर्वौषधिजलेन। ॐ दाौषधि देवेभ्यं श्रीं जुगं प्राणं भूतस्यां समवेताग्रे भूतस्य जातः पतिरेक आसीत् सदाधरं कस्मै। हदिशा विधेम इति सर्वसुधिजलिनं पञ्चसस्य क्षेपणिविनियोगाः। ओं मासाश्रमेलाश्रमे पदवीतं समर्पयामि। ओं जाऔषधि देवेभ्यं श्रीं जुगं पुराणमनोपे हिरण्यगर्भगर्भस्थं हिमविजयभावसु अनन्त पुण्यफलदमतः शान्ति व्रजसमे। ओं अग्रे वैतं भगवत वासुसुविते वरुणाय नमः। ओं वरुणस्य ऋषस्तमरमसे वरुणाय रुदसदनमादसे वरुणाय स्कन्धो तनिष्ठः वरुणाय नमः। वरुणम् आवाहयामि। वरुणमत्रागच्छ। ओं भूर्भुवः स्वः ओं भूर्भुवः स्वः इन्द्रादिदशदेवपाणिभ्यं नमः। ओं त्रातारविन्द्रमवितारविन्द्रं हवे हवे सुसुरमारविन्दं होयामिश्चक्रं पुरुषो मघवाधात्रीन्द्रम् इन्द्रं इन्द्रादि दश दिगपाळिभ्यं नमो। इन्द्रादि दश दिगपाळिभ्यं अत्रागच्छ। ओं भूर्भुवः स्वः ग्रामदेभ्यं नमः। ओं अम्बे अम्बे अम्बालिके नयमातिकचन्द्रुकं सुभद्रिकाङ्गाफलवासिनि भूर्भुवः स्वः ग्रामदेभ्यं नमः। ग्रामदेभ्यं अत्रागच्छ। इह तिष्ठ अत्राधिष्ठानं कुरुत मम पूजा गृहाणाम्। ओं अग्रे गणपतये नमः। ओं गणानां त्वां गणपति हवामहे प्रियाणां त्वां प्रियपति हवामहे निधीनां त्वां निधिपति हवामहे वासो मम गणपत्याद्यत घटपूजित पञ्चदेवताभ्यं आसनं नमः। गणपत्याद्यत्र घटपूजित पञ्चदेवताभ्यं पादासनं नमः। गणपत्याद्यत्र घटपूजित पञ्चदेवताभ्यं पाद्योदकं नमः। गणपत्याद्यत्र घटपूजित पञ्चदेवताभ्यं शिरसे अर्घ्यं स्वाहा। ओं प्राणो प्रतिष्ठामन्त्रस्य ऋग्यजुः सामछन्दांश्रे श्रीचतनरूपिणं प्राणशक्तिदेवता जस्ते प्राणपशु प्रविष्टदेवानागमनवितस्तया त्वमान् समृतवान् हिंसो जजमानाय गच्छ पुलारविन्द यतपत्रनेत्रं जस्ते स्तुषु प्राणसु प्रतिष्ठ भव। पञ्च इन्द्रियाणि पञ्चभूतानि वाक्मनतचक्षु श्रोतघ्रत प्राण पञ्च विंशानि तत्त्वानि। ओं सुखं चिरन्तु तिष्ठतु स्वाहा। मनोरोजा यज्ञमिमं समहं दधातु तनोत्तरिष्टयज्ञं विश्वदेवाशयमादयन्तु मे प्रतिष्ठिताः। ओं आङ्घ्रीं कोलं जङ्गवंशेति मन्त्रस्य गणनारायणे रुद्रे अम्बिके पञ्चदेवताभ्यं शिरसे स्वाहा। ओं आङ्घ्रीं कोलं जङ्गवंशेति मन्त्रस्य कौस्तुभ विरूपाकरोषि देवी गायत्री छन्द गणपति आद्यत्र घटपूजित पञ्चदेवताभ्यं शिखाय भूषटः। ओं आङ्घ्रीं कोलं जङ्गवंशीति मन्त्रस्य कौस्तुभ विरूपाकरोषि देवी गायत्री छन्दः इदं शिखाय भूषण नेत्राभ्यं हृदयाय नमः। वामस्कन्धे ज्ञानाय नमः। दक्षिणस्कन्धे धर्माय नमः। ओं आधार शक्ते नमः। पृथिव्यै नमः। अनन्ताय नमः। धर्माय नमः। सोमाय नमः। कूर्माय नमः। इह दिवसितः इह प्राणसु प्रतिष्ठ भव। পঞ্চামৃতজলিनं স্নানিয়ং ভূষটः। ওং এটা না সেটা পঞ্চামৃতটা এটা। ওং পঞ্চামৃতময়া নিত্যং পয়দধে ঘৃতাं শর্করা চ সমাযুক্तं স্নানাर्थं प्रतिगृह्यतां इदं पयो पृथिव्यां दिव्य अन्तरिक्षः वनस्पतय पयेन तृप्तयामि। ओं इदं दधिक्रावणसकरिष्ठा जिसरस्य वाजिनं सुरभिनं खकरुतां प्रयाः घोषितारि दधि नमः। ओं मधु मधु मधुवातारुतायते मधुक्षरन्ति सिन्धव माधिनर सन्तोषदेहे मधुभ्य नमः। तेजसि शुक्रमस्य धामनासि पृथिवीतं शर्करा च समायुक्तं स्नानार्थं पृथिवीतं। ओं इदं भगवतो घृतकरुणप्रवरस्य दधिचिमावाग्ने पञ्चामृतशोधने विनियोगः पञ्चामृतलिनं स्नानिभूषट गणपत्याद्यत्र घटपूजित पञ्चदेवताभ्यं गन्धं नमः। ओं किं गन्धं धरादुष्टा नित्यपृष्ठा कृष्णिनी ईश्वरो सर्वभूतानां इदं चन्दनं नमः। सिन्धुरिव प्रार्थने सुघनासु वातः प्रमिह पदन्ति घृतेषु धारा इति सिन्दूरं नमः। धूपं स्वाहा। ओं वनस्पतिरसो दिव्य गन्धादुगन्धामृतम् आघ्रेय सर्वदेवानां धूपमुदयतं धूपान्ते आचमनीयं नमः। दीपं स्वाहा। सान्यं च वर्ति संयुक्तं वनिनां दुदितं मया दीपान्ते आचमनीयं नमः। इति दीपेभ्यो नमः। दीपान्ते आचमनीयं सिद्धये सन्तु। ओं असणापक्षं निधनापक्षं आवाहनं संस्थापनं। सकलीकरणं स्वनिरोधनं गणे नारायणे रुद्रे अम्बिके पञ्चदेवताभ्यङ्गमृतं भोजनमस्तु भवतु वा सुसुविते विनियोगः। गणपत्याद्यत्र घटपतित पञ्चदेवताभ्यं प्राणाय स्वाहा, उदनाय स्वाहा, समानाय स्वाहा। आवाहनं संस्थापनं सकलीकरणं स्वनिरोधनमिदं विनियोगः। ॐ आवाहनं संस्थापनं सकलीकरणं सनिरोधनं धेनुर्मुद्रामृतिकरणं महामुद्रा शिरसे स्वाहा। शिखावसन्नत्राभ्यङ्बुधोदयाय नमः। प्राणाय स्वाहा, उदनाय स्वाहा, समानाय स्वाहा। चण्ड नैवेद्यं नमः। चण्ड नैवेद्यार्थे क्रमुकं नमः। क्रमुकार्थे पुनराचमनीयं नमः इति विनियोगः। क्रमुकार्थे पुनराचमनीयं नमः इति विनियोगः। ॐ अग्रे वृत्तं गणपतये नमः। ॐ आयुर्देहि जसरदेहि श्रियं देहि तमेव च पुत्रं पुत्रं पौत्रं च देहि मे गणनायक। वक्रतुण्डं महाकायं सूर्यकोटिसमं प्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। खर्वहं स्थूलतनो गजेन्द्रवदनं लम्बोदरं च सुन्दरं प्रसन्नः मधुपलब्धं व्यालोलगण्डस्थलं दन्ताघात विदारितारिरुधिरे सिन्दूरं शोभाकरं वन्दे तं शैलसुताः सिद्धिप्रदकामदं गणपतये तव चरणारविन्दुगणे सगन्धं मन्त्रं पुष्पाञ्जलिं। ॐ वरुणस्य प्रपस्मिन् जलानामधिकारिणि मोक्षसि भूमिसुत बुधश्च गुरुश्च शुक्र शनि राहुकेतवं कुर्वन्तु सर्वमङ्गलम्। ॐ आदित्यादि नवग्रहेभ्यः नमः। ॐ चतुर्दन्तं गजारूढं वज्रपाणि पुरन्दर प्रातिपत्य सुधातवे नानाभरणभूषितम् इन्द्राग्नियमनरुत्य पूर्णधनाधिपा शङ्करं वज्रजनिष्ठं अनन्तं पातु सर्वदा। इन्द्रादिदोषपाणिभ्योर्भावराख्यथ पुष्पाणिर्भूषटः। ॐ स्थानेश्वरि नमस्तुभ्यं रौप्य सख्यं प्रदायिनि स्थानकामो प्रदेवी सदा मङ्गलकारिणि आयन्तो यजमानस्य दुरितक्षकारका ग्रामदेवी तव चरणारविन्दुगणे सगन्धं मन्त्रं पुष्पाञ्जलिं समर्पयामि। ॐ स्वस्ति नरेन्द्रबुधश्रवाः स्वस्ति न पूषा विश्ववेदा अरिष्टयज्ञं समं दधातु विश्वदेवासमादयन्तु मे प्रतिष्ठितः। ॐ स्वस्ति पुण्याहं पुण्याहं गोब्राह्मणेभ्यः राज्ञ प्रदानं शान्तिर्भवन्तु। विष्णु और विष्णु विष्णु शुक्लं वरं धरं विष्णु शशि वर्णं चतुर्भुजं प्रसन्नं वदनं ध्याये स्मृते सकल कल्याणं भाजन पुरुषोत्तमजं नित्य व्रजामि शरणं हरे। शङ्खचक्र गदापाणि द्वारिका निलयश्रीयुत गोविन्दं पुनरीकाक्षं रक्ष मां शरणागतः। अद्योहनि विशिष्ट भवदेशे कार्तिकमासे कृष्णपक्षे चतुर्दशायां तिथौ वासरे अद्य बृहस्पति ब्रह्म पूजा सावित्री मण्डले लक्ष्मी सरस्वती जय दुर्गा पूजा लक्ष्मी महालक्ष्मी देवी पूजा कर्मणि कर्मारम्भिकृते यदातारवर सर्वे नवग्रहो साम्यक रूपेण इनकदास्था फलदा भुन्तु शुभं शुभानिर्भुन्तु सङ्कल्पितकर्मणि शुभमस्तु शोभारे भवन्तु। ॐ जजाग्रतिद्रमदयते तथैवैते दुरङ्गमं ज्योतिषां ज्योतिरेकं शिवतनमन शिव सङ्कल्प पकाइदियो सङ्कल्पित कर्मणि शुभं गोडा धरिदियो। ॐ जजाग्रतिद्रमदयते तथैवैते दुरङ्गमं ज्योतिषां ज्योतिरेकं शिवतनमन शिव सङ्कल्पमस्तु। ॐ अग्रे गणे नारायणे रुद्रे अम्बिके पञ्चदेवता पूजा कर्मणि विनियोगः। ॐ भर्व स्वाहा नारायणे नमः। ॐ तद्विष्णु परमपदं सदा पश्यन्ति श्रेयः चक्षुरादिदिवः नारायणे नमः। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय नारायणाय आसनं नमः। नारायणाय पादासनं नमः। नारायणाय पाद्योदकं नमः। नारायणाय शिरसे अर्घ्यं स्वाहा। पञ्चामृतजलं स्नान्यभूषट गन्ध सिन्दूरं पुष्पाभ्यं सम्पूज्य धूपं स्वाहा। ॐ वनस्पते रसदिव्य गन्धादो गन्धामृतम् आघ्रेय सर्वदेवानां धूपं धूपान्ते आचमनीयं नमः दीपं स्वाहा। संयुक्तं मणिनां योजितं मया। मयते पादिके तुभ्यं दीपयामि निवेदे नारायणाय दीपान्ते आचमनीयं नमः इति विनियोगः। ॐ नारायण समर्पयामि। ॐ नीलाद्रौ शङ्खमध्ये शतदलकमले रत्नसिंहासनस्थं सर्व अलङ्कार नवघनरुचिरं संस्कृतचाग्रदीनं भद्रायां वामभागरथचरणयुक्तं ब्रह्मरुद्रेन्द्रसेव्यं देवानां सारमिक सदनपरिवृतं ब्रह्मदारो स्मरामि। शान्ताकारं भुजगशयनं पद्मनाभो सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगैर्भिध्यानगम्यं वन्दे विष्णुं भवभयहर सर्वलोकैकनाथं। ॐ नारायणाय तव चरणारविन्दुगुणे सगन्धं मन्त्रं पुष्पाञ्जलिं गुणेन रुद्रदेवाय नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुरुषवर्धनम् उर्वारुकमिव वन्दनात् मृत्युर्मुख्यमामृतात् नमो शिवाय नमो धवलेश्वराय नमो महेश्वराय भगवत वासुदेवाय महेश्वराय नमः। पादासनं नमः। पाद्योदकं नमः। शिरसे अर्घ्यं स्वाहा। इदं पञ्चामृतजलं स्नानेवचट गन्धसिन्द्रं पुष्पाभ्यं सम्पूज्य धूपं नमः। रुद्रे अम्बिकाय नमः। ॐ अम्बे अम्बे अम्बालिके नयमातिकसं सुखं सुभद्रकं पुरवासिनि भूर्भुवस्वः अम्बिकाय नमः। अम्बिकां आवाहयामि। अम्बिकामासनं नमः। पादासनं नमः। पाद्योदकं नमः। शिरसे अर्घ्यं स्वाहा। पञ्चाम्बिकाय पञ्चामृतजलं स्नानेवचट गन्धसिन्दूरं पुष्पाभ्यं सम्पूज्य धूपं स्वाहा दीपं स्वाहा। ॐ वनस्पतिरसोदिव्यगन्धाद्गन्धामृतम् आग्रेय सर्वदेवानां दीपं ज्योतं दीपान्तयाचमनीयं नमः। विनियोगः। बहु सिद्धये सन्तु। ॐ इदं सिद्धे सन्तु समर्पयामि। गुणे नारायण रुद्रे अम्बिकाय नमः। अम्बिका देव्यं प्रज्योतं विनियोगः। ॐ अम्बिकाय नमः। ध्याये सुवर्णवर्णाभ्यां त्रिनेत्रां चारुहासिनी उद्य त्रिशूलनिभरणाङ्गमयी वं भैरवस्व मार्तण्डभैरवाय सूर्याय गुणे नारायण रुद्रे अम्बिके भास्करदेवाय नमः। मार्तण्डभैरवाय सूर्याय आसनं नमः। मार्तण्डभैरवाय सूर्याय पादासनं नमः। मार्तण्डभैरवाय शिवाकराय विद्महे प्रभाकराय धीमहि तन्नो जीवो प्रचोदयात्। इदं मार्तण्डभैरवाय सूर्याय पाद्योदकं नमः। शिरसे अर्घ्यं स्वाहा। गन्धसिन्दूरं पुष्पाभ्यं सम्पूज्य पञ्चामृतजलं स्नान्यं गोचट धूपं स्वाहा। ॐ वनस्पतिरसदिव्य गन्धाद्यो गन्धामृतम् आग्रेय सर्वदेवानां धूपं धूपान्ते आचमनीयं नमः। दीपं धान्यन्तवर्ति संयुक्तं मणिनां विदितं मया मयते पादिते तुभ्यं दीपयामि निवेदे दीपान्ते आचमनीयं नमः। भगवतो वासुदेवे विनियोगः। ॐ इदं विनियोगः। नमस्तेस्तु सूर्यसहस्रभानवे। ॐ मार्तण्डभैरवाय सूर्याय नमः। नमस्तेस्तु सूर्य सहस्रभानवे दत्तमर्घ्यं मया भानु गृहाणं परमेश्वर। उदये ब्रह्मणरूप मध्याह्ने तु महेश्वर। अस्तमाने स्वयं विष्णु त्रिधा विरञ्चि नारायण तमुने नमः। जवाकुसुमसङ्काशं काश्यपयं महाद्युति धन्तारी सर्वपापघ्नं प्रणतस्मै दिवाकरं। मार्तण्डः भैरवाय सूर्य स्वाहा। शिरसे अर्घ्यं स्नान्यभूषटो साविदेभ्यं गन्धसिन्दूरं पुष्पाभ्यं सम्पूज्य सावित्रीदेभ्यं धूपं स्वाहा। ॐ वनस्पतिरसदिव्य गन्धाद्गन्धामृतम् आग्रेय सर्वदेवानां धूपं धान्यन्तवर्ति संयुक्तं मणिनां दुदितं मया मयते पादिते तुभ्यं दीपयामि निवेदे दीपान्ते आचमनीयं विनियोगः। इदं सावित्रीदेवीभ्यं नमः। ॐ शरणस्थितं वेदमाता ब्रह्मदेवसमासिता। अस्मिन् यज्ञे सदा यूयं मातृवत् परिरक्षिताः मुक्ताः दामालसत्कण्ठा मुनिर्भिस्तुतिपाठकैः सिद्धदेवगणिजुष्टा कुमारी विष्टसेवितां इदं सावित्री देवी नमः। सावित्री लोकजननी सर्वपाप विमोचिनी मया अर्पितां इमं देवी गृहाणाहं परमेश्वरी। इदं सावित्री देवी तव चरणारविन्दुगणे समन्धं मन्त्रं पुष्पाञ्जलिं समर्पयामि। भगवत वासुसविते लक्ष्मी गणेशदेवाय आसने पंचपुष्पाणि ओं रम्य सुवनं दिव्यां सर्वसुखं करं शुभ आसमनं च मया दत्तं गृहाणां परमेश्वरः परमेश्वरी। लक्ष्मी गणेशदेवाय आसने पंचपुष्पाणि पादासने षट्पुष्पाणि पाद्यन्त पादरदेव जगद्वन्दे सनातने मयोते पादिते तुभ्यं एतत् पाद्यं प्रति गृह्यतां स्वागतं पुष्पं ओं इदं भवत वासुस्वे स्वागतं पुष्पं ओं अवतर सुस्वागतं भोः स्वागतं भोः आगच्छन्तो मा भाग लक्ष्मी गणेशदेवाय नमः। ओं अवतर अवतर भवान् सवाहनाय सपरिवाराय साङ्गोपसाङ्गाय मम उपनीतं स्वर्गलोकं परित्यज्य मर्त्यमण्डले मम गृहे मर्त्यमण्डले मम गृहे यः तिष्ठ तावत् पूजा करिष्यामि तावत् त्वं स्वस्तिरा भव। स्वागतं पुष्पं तुभ्यं सम्प्रोदते शिरसे अर्घ्यं स्वाहा। ओं अर्घ्यं गृहाणां देवदेवेशं गन्धपुष्पाक्षतैः सह करुणाकरमे देवं गृहाणार्घ्य नमस्ते इति अर्घ्योदकं नमः। शिरसे अर्घ्यं प्राणप्रतिष्ठा। ओं प्राणप्रतिष्ठा मन्त्रस्य ऋग्ददो सामछन्दां श्री श्रीचतनरूपिणं प्राणशक्तिदेवता जस्ते हे प्राणपुष्पप्रविष्टदेवानां मनोवित्तस्ते आत्ममान् समवृतवान् हिंसदमानाय गच्छ पुरारविन्द यतवत्र नेत्रं जस्तेस्तु सुप्राणसुप्रतिष्ठ भव। पञ्च इन्द्रियाणि पञ्चभूतानि वाक्मनो चक्षुश्रोतव्रत प्राण पञ्चविंशारि। ओं एकदन्ताय विद्महे लम्बोदराय धीमहि तन्नो दन्ते प्रचोदयात्। एकदन्ताय विद्महे लम्बोदराय धीमहि तन्नो दन्ते प्रचोदयात्। इति एकदन्ताय विद्महे लम्बोदराय धीमहि तन्नो दन्ते प्रचोदयात्। इति गणपति गायत्रीभ्ये नमः। शिरसे स्वाहा शिखाभूषणनेत्राभ्यां भूषट। ओं महिनं पयोसे देहि। बियट के दिए थे। नेत्रदानं तुभ्यं उपतिष्ठतां। ଏଇଟା ହେଇଯିବ ରେ, ଟିକେ କଳା ଟିକେ କରିଦେ ଆଉ। ओं महिनां पयोसे देहि वचर्मे देहि इति वामनेत्रे। ओं महिनां पयोसे देहि पचर्मे देहि दक्षिण नेत्रे। इदं भवत वासुसविते षडाङ्गन्यास कर्मणि। ओं आङ्घ्रीं कोणं जङ्म इति मन्त्रस्य शिरसे स्वाहा। ओं आङ्घ्रीं कोणं जङ्मंसीति मन्त्रस्य शिखाय वोषड। ओं आङ्घ्रीं कोणं जङ्मन्ति नेत्राभ्यं वोषड हृदयाय नमः। इह जीवसितः इह प्राणसु प्रोतिष्ठ भवः। ओं महालक्ष्मी देव्यां नमः। महालक्ष्मी देव्यं इह ओं प्राणप्रतिष्ठा मन्त्रस्य प्रजापतिरोषे गायत्री छन्दः। महालक्ष्मीर्देवता श्रियस्ते लक्ष्मीस्य पत्नी अहोरात्र पार्श्वकेत्राणि मुमैषाणं सर्वलोकं महिषाणं। ओं आङ्घ्रीं कोलं जङ्मं शैत्य मन्त्रस्य प्रजापतिरेषे गायत्री छन्दः। महालक्ष्मीदेव्यं इह दिवसितः इह प्राणो सुप्रतिष्ठ भवः। प्राणप्रतिष्ठा मन्त्रस्य ऋग्जदोषामछन्दां श्री श्रीचेतनरूपिणं प्राणशक्तिदेवता। ओं मनोरुजयज्ञमिमं समं दधातु तनतः अरिष्टयज्ञं विश्वदेवाश्रयमा दयन्तु मे प्रतिष्ठितः। भगवत वासुसविते शिरसे स्वाहा शिखाय नेत्रामहं हृदयाय नमः। इह जीव। निवसितः यः प्राणो सुप्रोतिष्ठ भवः। ॐ कमलासनाय विद्महे हरिप्रियाय धीमहि तन्नो लक्ष्मी प्रचोदयात्। कमलासनाय विद्महे हरिप्रियाय धीमहि तन्नो लक्ष्मी प्रचोदयात्। कमलासनाय विद्महे हरिप्रियाय धीमहि तन्नो लक्ष्मी प्रचोदयात्। इति लक्ष्मी गायत्रीभ्यं नमः। शिरसे स्वाहा, शिखाय वोचन्यत्राभ्यं हृदयाय नमः। भगवत वासस्विते विनियोगः। कदळ ଟିକେ ओं महिनाहं पयोसे देहि वचरमे देहि भगवत वासुसविते इदं चक्षुमे तर्पय इति वामनेत्रे चक्षुमे तर्मय इति दक्षिणनेत्रे इतं यः दिवसित यः प्राणो सुप्रोतिष्ठ भव। ओं आधार शक्ते नमः पृथिव्ये नमः अनन्ताय नमः धर्माय नमः सोमाय नमः कुर्माय नमः। ओं वामो स्कन्धे ज्ञानाय नमः दक्षिणस्कन्धे धराय नमः धर्माय नमः। उर्मिळितो गोविन्दं प्रजयतं इह दिवसितः इह प्राणो सुप्रोतिष्ठो भव। लक्ष्मीगणेशदेवाय पञ्चामृतजलनं स्नान्य भूषटा। ओं पञ्चामृतमया नित्यं वदति घृतं शर्करा च समायुक्तं स्नानार्थं प्रतिगृहीतं पञ्चामृतजलनं लक्ष्मीगणेशदेभ्यं स्नान्यं भूषटः। गङ्गोदकेन स्नानम्। ओं मन्दाकिनी जदवारे सर्वपापं हरं शुभः स्नानं भवतु तर्वे आत्रेय सरोजगङ्गा पुष्या च कौशिकी गोदावरी वियद्गङ्गा नर्मदा मणिकर्णिकाः सप्ततीर्थ समायुक्त सुगन्धित जलिन स्नानं सुगन्ध निर्मलं जलं कर्पूरेण प्रपूरितं जीवनं सर्वपापघ्नं प्रणतस्मि दिवाकरमिति सुगन्धितजलेन स्नान्यभूषण। शुद्धोदकेन स्नानम्। उष्मोदक निर्मलं च सर्वसुगन्ध्यसंयुक्तं उष्मोदकेन स्नान्यभूषटः। इदं देवानां जलोधारकं दद्यात् देवानाम् अपि देवानां ओं देवानामपि देवान् दुई हात के खाली देवानामपि देवानां देवानां दैवताय च आचम्यं कल्पयामासं सुधनं सुदीयतवे इति सुधोदकेन स्नान्यं भूषट। वस्त्रं नमः। ओं सर्वभूषाधिके सौम्ये लोकलज्जा निवारणे सर्वतोपादितं मां दिव्यवस्त्रं परिध्यतामिदं वस्त्रं नमः। इदं जाहरजमं गन्धं नमः। श्रीखण्ड चन्दनं दिव्य वर्णाढ्यो सुमनोहर विलोपेन सुरश्रेष्ठ चन्दनस्य महापुण्यं चन्द्रसिन्दुरेव प्रार्थनेषु गणासु मातः प्रमेह वदन्ति घृतसुधारा इति सिन्दूरं नमः। पुष्पमाल्यं नानावर्णं सुपुष्पाणि पद्मरक्त कैमन्दार पारिजातानि सुमालानि सुगन्धानि मालित्या विनय प्रभो मया हुतानि सर्वाणि पुष्पाणि विनिजयेत् इति पुष्पमाल्यं नमः। भगवत वासुस्मृति धूपं स्वाहा। ओं वनस्पतिरसदिव्य गन्धादो गन्धामृतम् आग्रेय सर्वदेवानां धूपयुतं सान्ध्यहं संयुक्तं बलिना योजितं मया मया ते पादिजतोभ्यं दीपयामि निवेदे दीपाधूपान्ते आचमनीयं नमः। दीपान्ते आचमनीयं नमः इति विनियोगः। लक्ष्मीगणेशदेवाय नमः। लक्ष्मीगणेशदेवभ्यं अमृतं भोजनमस्तु। ओं स्नापक्षं नटनापक्षं आवाहनं संस्थापनं सकलीकरणं सनिरोधनं गौणे नारायणी रुद्रं भवतवासुस्विते लक्ष्मी गणेशदेवभ्यं अमृतं भोजनमस्तु। प्राणाय स्वाहा, उदनाय स्वाहा, समानाय स्वाहा। वं आवाहनं संस्थापनं सकलीकरणं सनिरोधनं शिरसे स्वाहा। इदं महालक्ष्मी प्रयसन्तु इदं लक्ष्मी गणेशदेवाय अमृतं भोजनमस्तु। ओं अग्रे गणपतये नमः। ओं नमो गणेश विघ्नेश गिरिजानन्दन प्रभो मम विघ्न न्यत्यासु सर्वसिद्धि प्रतो भव। एकदन्तं महाकायं कपिलगजकर्णकं बाले चन्दनं गजाननं। বিদ্যারম্ভে বিবাহেশ্চ সম্পদে বিপদে ঘরে গণেশ স্মরতে নিত্যং মহাপাতকনাশনম। ওং বক্রতুণ্ডং মহাকায়ম সূর্যকোটি সমম প্রভঃ নির্বিঘ্नं কুরু মে দেব সর্বকার্যেষু সর্বদা। খর্বং স্থূলতনু গজেন্দ্রবদनं লম্বোদরं চ সুন্দর প্রসন্ন মধুপলব্ধं ব্যালুলগণ্ডস্থलं দন্তাঘাতবিদারিতারিরুদ্রে সিন্দুরং সভাকরং বন্দে তাং শৈলসুতাः সিদ্ধিপ্রদো কামদं। গণপতয়ে তব চরণারবিন্দযুগলে সগন্ধং মন্ত্রং পুষ্পাঞ্জলিং সমর্পয়ামি। ওং অগ্রে মহালক্ষ্মী দেবীভ্যাং নমঃ। ইদং মহালক্ষ্মী দেবীভ্যাং নমঃ। ওং নায়জা ভগবত বাসু মহালক্ষ্মী নমঃ। ওং লক্ষ্মী ক্ষীররাজতনয়া শ্রীরঙ্গধামেশ্বরে দেবদেবদাসী বিনীতা দীপে কঙ্কুরাः শ্রীমন্মন্দকটাক্ষলব্ধাঙ্গ ব্রহ্মেন্দ্র গঙ্গাধরম তাং ত্রৈলোক সরসজনাং বন্দে মুকুন্দं প্রিয়াম তেজরূপাं কনককলশं হেমপদ্মাं দধানাম আদ্যাশক্তি সকলজননী বিষ্ণুবামাঙ্ক সংস্থাম। ওং নমস্তেস্তু মহামায়ে শ্রীপীঠে সুরপূজিতে মহালক্ষ্মী নমস্তুতে। নমস্তে গরুড়ারূঢ়ে কুলসুর ভয়ঙ্করে সদা যজ্ঞ সমারম্ভে বরদা শুভদা ভব। ওং মহালক্ষ্মী নমস্তুতে। ওং যা দেবী সর্বভূতেষু মাতৃরূপেণ সংস্থিতা, যা দেবী সর্বভূতেষু ধনরূপেণ সংস্থিতা, যা দেবী সর্বভূতেষু ইদং বিদ্যারূপেণ সংস্থিতা, যা দেবী সর্বভূতে নমস্তস্যै নমো নমঃ। ওং নম লক্ষ্মী দেবী নমস্তুভ্যং মচলা ভব সর্বদা মম মঙ্গল বৃদ্ধিতং বরং দেহি তদ্বিতং। মহালক্ষ্মী তব চরণারবিন্দ যুগলে সুগন্ধং মন্ত্রং পুষ্পাঞ্জলিং সমর্পয়ামি। ওং স্বস্তি পুণ্যাহং পুণ্যাহং ইমস্তু গোপ্রাণেভ্যः राज्ञ प्रजानां शान्तिर्भुन्तु। विष्णुवर विष्णु विष्णु शुक्लाम्बरं धरं विष्णु शशिवर्णं तद्रभोजं प्रसन्नं वदनं ध्याये स्मृते सकलकल्याणं भाजन पुरुषोत्तमजं नित्य व्रजामि शरणं हरि। अद्योहनि विशिष्ट भवदेशे अद्य कार्तिकमासे कृष्णपक्षे चतुर्दशायां तिथौ वासरे जेहे अद्य बृहस्पतिवासरे स्वाति नाम नक्षत्रे तुलाराशुस्थिते श्रीचन्द्रमसि तुलाराशुस्थिते श्रीभास्करे कुण्डलस्य गोत्रस्य आयुष्मानः बक्लिदेवभ्यं तस्य गृहे सर्वशुभफलप्राप्ते आयु परमायु धन जन गोपाल फलप्राप्त्यार्थं इदं महालक्ष्मी गणेशदेवाय चरणारविन्द प्राप्तये যথাশক্তি ইদং বিপণী পূজা কর্মণে লক্ষ্মী গণেশ পূজা কর্মণে কর্মারম্ভে কৃতে যদাতরবর সর্বে নবগ্রহ সামগ্রূপেণ একদাস্তা ফলদা ভবন্তু শুভং ভবন্তু শোভানিরে ভবন্তু। যা তো ভগবান যা ঠিক। ଅରିଜିନାଲ ଗୁଆ ଘିଅ। ହଁ, ବଢ଼ିଆ ନା ଆଉ। ଏ କିଣି ଆଣିଛ ନା ସବୁ? ନାଇଁ। ଦୋକାନରେ ରଖିଛ? ନାଇଁ। ଆଉ? ଏଇ ଗାଈ ଗୋଟେ କ୍ଷୀର ଦେବ ସରଗା ଟିକେ ଟିକେ ରଖିକିନା। ନାହିଁ ବୋ ଏଇଗା। ଗା ଦୋକାନରେ ବିକ୍ରି ପାଇଁ। ହଁ, ନାଇଁ, ଭଲ ରଖିଛ ନା ନିଜେ ତ। ତମ୍ ଅଗ୍ନି ପ୍ରଣମି ଦୁରିତ ପ୍ରଜା ପ୍ରବାହ ଗଚ୍ଛ ଜଳେନ ଭୁକ୍ଷ ଜଳେନ ଭୁକ୍ଷ। ଓଂ ଅଗ୍ନି ପଞ୍ଚାକ୍ଷରେତ୍ୟସ୍ୟ ମନ୍ତ୍ରସ୍ୟ ମେରୁପୁରୁଷେ ସୁଶୀତଳ ଛନ୍ଦ କୁର୍ମର ଦେବତା ଦକ୍ଷିଣତମ କିରବ ନାରାୟଣ ରୁଦ୍ରେ ଅମ୍ବିକେ ପଞ୍ଚଦେବତାଭ୍ୟାଂ ନମଃ। ଭଗବତ ବାସୁସୁତେ ବିନିଯୋଗ। ବହୁତ ଗୋଟେ ରେଟ୍ ନେବନି ଆଉ। କିଏ? ହଁ ପରା। ଇଦଂ ଭୁବଃ ଓଂ ସୁସ୍ୱାହା ଇଦଂ ସ୍ୱାହା। ओं भर्व स्वाहा तत्सर्वितर्वण्णं भर्गो देवस्य धीमहि धियो प्रचोदयात् इति विनियोगः तेन त्वं प्रचोदितं। ओं इदं नमो ब्रह्मण्यदेवाय ओं गोब्राह्मण्यहिताय च। আমার গাঁ তেলিয়াকু বর্ষা। ইদং ভুবः ওং সুস্বাহা ইদং স্বাহা ওং ভুর্ব স্বাহা তৎসর্বিতর্বণ্যং ভর্গো দেবস্য ধীমহি ধিয়ো নः প্রচোদয়াৎ। ইদং অগ্নি অগ্নায় নমঃ অগ্নিবরুণাভ্যং উদয়তাং। ওং স্বাহা ইত্যस्य মন্ত্রস্য প্রজাপতিಋষেः গায়ত্রী ছন্দ সুস্বাহা ইদং ভুর্ব স্বাহা সুস্বাহা। ওং প্রজাপতয়ে নমঃ স্বাহা ইদং প্রজাপতয়ে কালসজ্ঞ বিশ্বদেবা কামসজ্ঞকা বিশ্বদেবা নমঃ স্বাহা ইদং অগ্নি বরুণাভ্যং পূজয়তাং। ওং ভুর্ব স্বাহা ইত্যस्य মন্ত্রস্য প্রজাপতিঋষে গায়ত্রী ছন্দ অগ্নির্বায়ুর্সূর্যেভ্য নমঃ। ওং ভুর্ব স্বাহা অগ্নির্বায়ুর্সূর্যেভ্যः। ওং প্রজাপতয়ে নমঃ স্বাহা ইদং প্রজাপতয়ে। ওং ইদং নমো ব্রহ্মণ্যদেবায় বিনিযোগः রক্ষাকরণ হোম কর্মণি বিনিযোগः। ওং পূর্বে রক্ষতু গোবিন্দম অগ্নে জাগরুড়ধ্বজः বরাহে দক্ষিণং পাতো নারসিংহসুনুরুত্যাং বরুণ্যাং কেশবরক্ষেত বায়ব্যাং মধুসূদন উত্তরে শ্রং পাতো ঐশান্যে পাতো বামন ঊর্ধ্বে গোবর্ধন কেয়দশানস কেশবম। অগ্নি অগ্নায় নমঃ স্বাহা ইদং অগ্নি বরুণাভ্য ভগবত বাসুসবিতে অগ্রে বৈতং। ওং ইদং তদেবাগ্নি তদাদিত্যা তদ্বায়ু তচ্চন্দ্রমা তদেব ব্রহ্ম তদাপসদ প্রজাপতয়ে নমঃ। ওং ইদম এষো দেবা প্রতিসন্ন সর্ব পূর্ব জাত সৌগর্ভন্ত সদনীষ্যমাণং প্রাং তিষ্ঠন্তি সর্বতোন্মুখ। ঐদং অগ্নি অগ্নায় নমঃ স্বাহা ইদং অগ্নি বরুণাভ্যাং। ওং গণানাং ত্বাং গণপত্যবামহে প্রিয়াণাং ত্বাং প্রিয়পত্যবামহে নিধিনাং ত্বাং নিধিপত্যবামহে বাসো মম গণপতয়ে সন্তুষ্টা ভব। ওং তদ্বিষ্ণু পরমপদং সদা পশ্যন্তি সূরয়ঃ চক্ষুরাদিদিব নারায়ণে নমঃ স্বাহা ইদং নারায়ণায়। ওং কমলাসনায় বিদ্মহে হরিপ্রিয়ায় ধীমহি তন্নো লক্ষ্মী প্রচোদয়াৎ। ওং শ্রেয়সতে লক্ষ্মী চ পত্না ওরাত্র পাশুগিত্রাণি মহালক্ষ্মী নমঃ। ওং গ্রামদেভ্যাং নমঃ। যদ্গ্রামে তদরণ্যে যদ্ভায়ং প্রতিপূজ্যতাং স্থানেশ্বরী নমস্তুভ্যং রূপে সখ্যং প্রদায়নি। ওং অম্বে অম্বে অম্বালিকনয়মাতিগোচন সুখং সুরং গ্রামদেভ্যাং নমঃ স্বাহা ইদং গ্রামদেভ্যাং। ওং আদিত্যাদিনবরীভ্যাং নমঃ। ওং নমঃ কৃষ্ণেন রসা বর্তমান নিবেশনমূর্তঞ্চ হিরণ্যেন সবিতারথেন দেবয়াতে ভুবনা নিবসন আদিত্যাদি নবগ্রীভ্যাং নমঃ। ইন্দ্রাদিদেবালিভ্য নমঃ। ওং চতুর্ধাত্রাতা রবীন্দ্রং মবিতা রবীন্দ্রং হবে হবে সুসুরমা রবীন্দ্রং হয়ামি চক্রং পুরুষো মগবাধাতৃন্দম ইন্দ্রাদি দশ দিগপালিভ্য নমঃ। ওং ইদং ভবত বা স্বস্বিতে সর্বগ্রহ হরিষ্ঠ শান্ত্যার্থম নবগ্রহ হোম কর্মণে বিনিয়োগः। ওং নমস্তেস্তু সূর্য সহস্রভানবে দত্তমর্ঘ্যং ময়া ভানু গৃহাণাহং পরমেশ্বর। ওং দিবাকর বিদ্মহে প্রভাকর ধীমহি তন্নো সূর্য প্রচোদয়াৎ। সূর্যমাগ্রেভ্যং সন্তুষ্টা ভব। ওং দিব্য শঙ্খতুষারাভম ক্ষীরদার্ণবসম্ভবম নমামি শচীনর্ভক্त्या শম্ভোর্मुकुटभूषणं रोहिण्याय विद्महे विदुसूत्राय धीमहि तन्नो चन्द्र प्रचोदयात्। চন্দ্রমাগ্রেভ্যাং সন্তুষ্টা ভব। সারে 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 মহাগ্রেভ্যাং সন্তুষ্টা ভব। ওং মঙ্গলমাগ্রেভ্যাং নমঃ। ধরণী গর্ভসংযুক্তং বিদ্যুৎ পুণ্যং সমಂ প্রভः কুমার শক্তি বিদ্মহে সুরাচার্য ধীমহি তন্নো ভৌম প্রচোদয়াতিথি মঙ্গলমাগ্রেভ্যং সন্তুষ্টা ভব। ওং ভ্রব স্বাহা ইদং বুদ্ধমাগ্রেভ্যং নমঃ। প্রিয়াঙ্গো কালিকা শ্যামাম রূপেণ প্রতিমা মম সৌম্যম সৌম্যং গুণপীতং নমামি শশিनं সুতং। ওং বুধ ইত্যस्य মন্ত্রস্য প্রজাপতি ঋষি। बुद्धरदेवता बुद्धमाग्रेभ्यं सन्तुष्टा भवो। ॐ शुक्रमाग्रेभ्यं गुरुमाग्रेभ्यं नमः। देवानां मूर्षिणां च गुरुकनकसन्निभं जगत्वन्द्यत्रलोकेशं प्रणमामि बृहस्पतिम्। ॐ उद्बुदैत्यस्य मन्त्रस्य प्रजापतिऋषि गायत्री छन्दः बृहस्पतिमाग्रेभ्यं सन्तुष्टा भवो। ॐ भुर्भुवः स्वः इदं सशुक्रमाग्रेभ्यं नमः। हिमकुन्द मृणालाभं दत्यानां परमं गुरु सम्यं सम्यं गुणोपेतं भार्गवहं प्रणमाम्यहं। ॐ उन्नतोऽसुनुचो विद्महे भृगुपुत्राय धीमहि तन्नो शुक्र प्रचोदयात्। शुक्रमाग्रेभ्यं सन्तुष्टा भव। शनिश्चराय नमः। ॐ नीलाञ्जन प्रख्य रविसोनो महाग्रह छायायं गर्भसम्भूतं वन्दे भक्त्या शनिश्चरः। सन्नुर्देवीरभीष्टयो आपभवन्तु पितये सञ्जरवि स्रवन्तु नः। शनिश्चरमाग्रेभ्यं सन्तुष्टा भव। ॐ राहुमाग्रेभ्यं नमः। ॐ यमकुन्दमुरलालाभं दत्यानां परमं गुरु सम्यं सम्यं गुणोपेतं त्वं राहु प्रणमामि। ॐ उद्बुदैत्यस्य मन्त्रस्य तन्नो राहु प्रचोदयात्। ॐ केतुमाग्रेभ्यं नमः। पोलाळधूम्रसङ्काशं ताराग्रह विमर्दनः रौद्र रुद्रात्मकं देवं तं केतु प्रणमाम्यहं। ॐ इदं केतो केतवे पेशवाभ्यं काण्डात् काण्डात् पुरोः पुरुषान्ति एवानुदुर्वव्रतनु सहस्रशते च केतुमाग्रेभ्यं सन्तुष्टा भव। ॐ आक्रोशनेन रजसा वर्तमानेन विश्रमूर्तं च हिरण्येन सवितारथेन सर्वेभ्यो नवग्रीभ्यः सन्तुष्टा भव। भगवत वासुसविते इदं श्रीमान् गणाधिपते नमः स्वाहा। इदमग्ने सन्तुष्टा भव। ॐ लक्ष्मीनारायणाभ्यं नमः स्वाहा। इदमग्ने सन्तुष्टा भव। ॐ भुर्भुवः स्वाहा उमामहेश्वराभ्यं नमः स्वाहा। इदं उमामहेश्वराभ्यं ब्रह्म सरस्वते नमः स्वाहा। इदं ब्रह्म सरस्वते आत्मदेवताभ्यं नमः स्वाहा। इदं आत्मदेवताभ्यं कुलदेवताभ्यं नमः स्वाहा। इदं कुलदेवताभ्यं मम यजमानस्य इष्टदेव्यं नमः इष्टदेवभ्यं। ॐ अम्बे अम्बे अम्बालिकनयमाधिकसंसुखं सुभदं तारिण्ये नमः स्वाहा। इदं तारिण्ये। ॐ भुर्भुवः स्वः ग्रामस्य सर्वेभ्यो ग्रामदेव्यं नमः ग्रामस्य सर्वेभ्यो ग्रामदेवताभ्य नमः। ॐ दोः शान्तेः अन्तरिक्षः शान्तेः वनस्पतयः शान्तिः आपोः शान्तिः। ॐ पुनस्तादित्या रुद्रा पुनर्समिद्धताः येन रथार्था बलिर्बद्धा जगवस्तोः सर्वेभ्यो देवादिभ्यं सन्तुष्टा भव। ॐ स्वस्ति पुण्याहं पुण्याः किमस्तु गोब्राह्मणेभ्यः राज्ञं प्रदानं शान्तिर्भवन्तु। विष्णुवर विष्णु विष्णु शुक्लमरं धरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्याये स्मृते सकलकल्याणं भाजन पुरुषोत्तमजं नित्य व्रजामि शरणमरे। शङ्खः चक्रगदापाणि द्वारिकानलयस्यूत अद्युहनि विशिष्ट भवदेशे कुण्डलस्य गोत्रस्य आयुष्मानवक्लिदभ्यं तस्य गृह सर्वरिष्ट शान्तिनिमित्तं अशुभफल निवारणार्थं धन धन गोपलक्ष्मी चतुर्वर्ग फल प्राप्ते अद्य विपणि पूजा कर्मणे लक्ष्मी गणेश देवाय चरणारविन्द प्राप्तये यथाशक्ति होम कर्मणि सर्वे नवग्रह एकदास्ता फलदा भवन्तु शुभं भवन्तु शुभानिर्भवन्तु। ॐ सर्वलक्षणं सम्पर्णं जटामुकुटमण्डितां सुदर्चामि कराभासं सुमरस्य मधुराधरं पीताम्बरं परिधानं सदा। ॐ स्नामुखं नदनामुखं आवाहनं संस्थापनं सकलीकरणं संयोधनं अमृतं भजनं। ॐ अग्निज्योतिरग्निज्योति चन्द्रज्योतिर्ज्योतिर्ज्योति आयुर्वदरूपेण दीपयामि निवेदे चन्द्रादिचतुर्धरणे विद्युदग्नितमेव च त्वमेव सर्वज्योतिषां विभूतयाः कर्पूरे अग्नि निराजनं कृत्वा विनियोगः। गंगा पानी पंचामृत पानी दुईटा राख। छेउपट्टि छिन्दियो न टिके हल्का टिके टिके। ଲଗେଇଦିଏ। ଏଇଟା ଲକ୍ଷ୍ମୀ ଯିବ ପୁରା ଘରକୁ। ଲକ୍ଷ୍ମୀ ଦେବୀ ଭ୍ୟ ନମ। ଲକ୍ଷ୍ମୀ ଦେବୀ ଭୂମି ସ୍ଥାନ ଯେ ଭୂତା ଭୂମି ସଂସ୍ଥିତାସ୍ତେନ ତୟା ଶିବାଜ୍ଞା ଅପସନ୍ତୁ ରାକ୍ଷାସ ପିଶାଚ ଯେ ସର୍ବେଭ୍ୟ ଦୁଷ୍ଟେଭ୍ୟ ମାଂ ରକ୍ଷ ରକ୍ଷ ଏସୋ ଦେବା ସର୍ବ। ସେଇଟା ଟିକେ ଲଗେଇ ଦିଅ ତ। ତାପରେ ଖାଲି ଅଗ୍ନିଟା ଶାନ୍ତି କରିଦିଏ। ଟିକେ ଲେଖି ଦେଇକି ଆସେ ବାହାରେ। ଦେଖା ଦେବା ନା? ହଁ, ଟିକେ ଦେଇଦେବା। ଟିକେ ଅଛି ଯେ ଟିକେ ହେଇଯିବ। ହାଇଟ୍ ଟିକେ। ଓଁ ମହାଲକ୍ଷ୍ମୀ ଦେବୀ ନମଃ। ଓଁ ମହାଲକ୍ଷ୍ମୀ ଦେବୀ ନମସ୍ତେସ୍ତୁ ମହାମାୟେ ଶ୍ରୀ ଲକ୍ଷ୍ମୀ ଜ୍ୟୋତି ମେଧା ସୃଷ୍ଟି ସ୍ୱଧା ତ୍ରୟାମତି ବଧୁଲଜ୍ଜା। ଏଇଠି ଟିକେ ଲଗେଇ ଦେଉଛି ବାବୁ। ମହାଲକ୍ଷ୍ମୀ ପ୍ରସନ୍ତୁ ଭଗବତବାସ୍ତୁତେ ବିନିଯୋଗ। ନମୋ ବ୍ରହ୍ମଣ୍ୟ ଦେବାୟ ବ୍ରାହ୍ମଣ ମହାଲକ୍ଷ୍ମୀ ମଚଳା ଭବ ସର୍ବଦା ଇତି ବିନିଯୋଗ। ସିଦ୍ଧି ସନ୍ତୁ। କିଟା ହବ? ହଁ, ବିନା ଜଳ ସତ୍ୟ ଚନ୍ଦ୍ରଂ ଗଚ୍ଛ ପୃଥିବୀं ଶୀତलं ଭବ ଯତ୍ର ଦେବ ତତ୍ର ଗଚ୍ଛ। ଓಂ ଦୀର୍ଘାୟୁର୍ପଚତ ବଳବୃଦ୍ଧିଂ ସମନ୍ୱିतं ମହାଲକ୍ଷ୍ମୀ ପ୍ରୟସନ୍ତୁ ଆୟୁଷ ବିଦ୍ୟା ବିବିଧଂ ପ୍ରୟସନ୍ତୁ। ସବୁବେଳେ ଦେଖେ ନା? ହଁ। ସେମିତି ତ। ମୁଇଁ ଯେତେବେଳେ ଗର୍ଭତା ଫର୍ବତା ହେଇ 5 ଟଙ୍କିଆ ଡବାକା ଲେଖି ଦେଇଥାଏ। ଗୋଟେ ଡବା ଆସେନି କି? ହଁ, 10 ଟଙ୍କା ଅଛି। ହଁ, ସେଇ ଯାକ ଲେଖି ଦେଇଥାଏ। ଏଠି ମଡ଼େଇ ଦେଇଥିଲା ଆଉ କ'ଣ। ଏଟା ବି ମୋର ଲେଖା। ଆଉ ଦିଅ ତ ଭାଇ, ଟିକେ ଇଏ ଦିଅ।